व्याख्या मुद्रां करसरसिजै पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानः श्रीरमृतविशदैरंशभिः प्लावयन्माम् आविर्भूयाद्दनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृत शौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृत शौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्मिन् महाभाष्य व्याख्याने। मान्याः, साम्प्रतं महाभाष्यस्य षष्ठाध्यायस्य प्रथमपादस्य व्याख्यानं चलति। अद्य अजादेर्द्वितीयस्य इति सूत्रस्य विषये भाष्ये कथं व्याख्यानं वर्तते तद्विषये वयं चिन्तयामः। तत्र काशिकादृष्ट्या विचारः पूर्वदिने सञ्जातः, अधुना भाष्यदृष्ट्या विचारः क्रियते। अत्र वार्तिककारः कथयति, द्वितीयस्य इति वचनम् अजादेः इति कर्मधारयात् पंचमी। अर्थात द्वितीयस्य इति अवचनम् अजारेति अजादेरिति कर्मधारयात् पंचमी इति वार्तिकमस्ति। तस्य व्याख्यानं विदधाति भाष्यकारः। कथयति अजादेर्द्वितीयस्य। अत्र द्वितीयस्य इति कथनम् अनावश्यकमेव। कथम् अनावश्यकम्? उच्यते अजादेः इति यत् पदं वर्तते, अच आदिः यस्य एवं भूता यः धातुः, तस्य द्वितीयस्य एकाचः द्वे भवतः इति तत्र तात्पर्यं नास्ति। अपितु अत्र षष्ठी समासः। नैषा बहुव्रीहि षष्ठी अज आदिर् यस्य सोऽयम् अजादिः अजादिरिति किं तर्हि कर्मधारयात् पंचमी वर्तते। अच आदिः इति अजादिः, अश्चासौ आदिः इति अजादिः। अजादेः परस्य, तत्र अजादे यदा पंचमी वर्तते तदा तस्मात् द्वितीयस्य इति सूत्रस्य विषयत्वात् अत्र परस्य इति सम्पद्यते। तदा द्वितीयस्य इति ग्रहणं विनैव अत्र द्वितीयस्य एकाचः द्वे भवतः। अतएव भाष्यकारः कथयति तत्र अंतरेण द्वितीय ग्रहणं द्वितीयस्यैव एकाचः भविष्यति। अत्र कैयटः अपि स्वीयम् अभिप्रायं प्रकटयति द्वितीयस्येति शक्यम् अवक्तुम् इति विषये। सः कथयति अजादेरिति बहुव्रीहि पक्षे सामर्थ्यात् अप्रथमार्थे प्रारम्भे विज्ञायमाने तृतीयानाम् अपि एकाचां द्विवचन प्रसंगात् द्वितीयस्य इति वक्तव्यम् इति रीत्या अत्र द्वितीयस्य इति कथनं वर्तते। कर्मधारय पक्षे त्यजादे रीति पंचमी निर्देशात् तस्मादितरस्य इति परिभाषा उपस्थानात् अनन्तरस्यैव कार्येण भाव्यम् तस्माद्धेतोः न व्यवहितस्य इति नार्थः द्वितीय ग्रहणेन तत्र व्याख्यानात् स्वपदार्थ प्रधानत्वात् अंतरंगत्वात् वा
कर्मधारे समासः एव आश्रयणीयः अजादेः इत्यत्र। अत्र नागेशः अपि कैयटस्य यद् व्याख्यानं वर्तते तत्र व्याख्यानात् स्वपदार्थप्रधानत्वात् इति विषये अत्र उच्यते। तत्पुरुषः समानाधिकरणः इत्यादि कर्मधारयोग्यपदानां समासाभावस्य सूत्रकारशैली सिद्धत्वेपि इ व्याख्यानात् कर्मधारः इति भावः इति पृथक्तया अतिरिक्तं समाधानं विहितवान् नागेशः। अत्र द्वितीयस्य इत्यस्य प्रत्याख्यान विषये पश्यन् आक्षेपोऽपि समागतः। द्वितीय द्विर्वचने प्रथमस्य निवृत्तिः वक्तव्या अटिटिषति अशिशिषति इत्यत्र प्रथमस्य निवृत्तिः करणीया भवति। किं कारणं? प्राप्तत्वात्, अतः तस्य प्राप्तिः भवति। एकाचे द्वे प्रथमस्य इत्यस्य अधिकारस्य सत्त्वात्, अतः अत्र प्रथमस्य निवृत्तिः अत्र वक्तव्या वर्तते। तत्र पुनः प्रश्नः भवति, ननु च द्वितीय द्विर्वचनं प्रथम द्विर्वचनं बाधिष्यते। अर्थात एकाचे द्वे प्रथमस्य इति यत् अधिकारसूत्रं तत्सूत्रम् अजादेः इति यद्द्वितीयं सूत्रं तेन बाधितं स्यात्। प्रश्नः भवति पुनः, कथम अन्यस्य उच्यमानम् अन्यस्य बाधकं स्यात्? अन्यस्य उच्यमानम् अन्यस्य बाधकं कथं स्यात्? तदा उच्यते असति खल्वपि संभवे बाधनं भवति। अत्र संभवे असति बाधनं भवति। अस्ति च संभवः यद् उभयं स्यात्, उभयस्य प्राप्तिः भवितुमर्हति। यदि सत्यामेव प्राप्तो निवृत्तिः उच्यते न तु असत्यां, तथा विशिष्टा प्राप्तिः हेतुत्वेन विवक्षिता प्राप्तेः विघातकाभावात्। अतः अत्र कश्चन नियमः अत्र करणीयः, येन प्रथमस्य तत्र अजादिषु धातुषु प्रथमस्य एकाचः द्वे न भवतः। तदा तस्य समाधानं वदति भाष्यकारः, न वा प्रथमा विज्ञाने द्वितीया प्राप्तिः अद्वितीयत्वात् न वा वक्तव्यम्। किं कारणं? प्रथम विज्ञाने हि सति द्वितीयस्य अप्राप्तिः स्यात्। यदा प्रथमस्य एकाचः द्वे भवतः तदा द्वितीयस्य न भवतः। किं कारणम्? अद्वितीयत्वात्। यतोहि सः अद्वितीयः भवति। न इदानीं प्रथम द्विर्वचने कृते द्वितीयः भवति। प्रथम द्विर्वचने कृते द्वितीयः न भवति इत्यर्थः। कस्तर्हि तृतीयः भवति। तद् यथा द्वयोः आसीनयोः तृतीये उपजायमाने न द्वितीयः भवति, कस्तर्हि तृतीयः भवति। न किंचित् उच्यते अकृते द्विर्वचने यो द्वितीयः तस्य भवितव्यम्। अत्र एवं नोच्यते अकृते द्विर्वचने यः द्वितीयः तस्य भवितव्यम् इति न किंचित् उच्यते। किं तर्हि कृते द्विर्वचने यो द्वितीयः तस्य द्विर्वचनं भविष्यति इत्युच्यते। तर्हि किं स्यात्? उच्यते अनारंभ समम् एवं स्यात्। अनारंभ तुल्यम् एतत् स्यात्। अटेः प्रथमस्य द्विर्वचनं स्यात् हलादिशेषः, द्वितीयस्य द्विवचनं हलादिशेषः। त्रयाणाम् अकाराणां पररूपत्वे अटिशति इत्येव रूपं स्यात्। तत्र द्वितीयं स्वरूपं न स्यात्। अतः उच्यते नानारंभ समम्, न नानारंभ समम्। अटे प्रथमस्य द्विर्वचनं हलादिशेषः इत्थं, द्वितीयस्य द्विर्वचनं हलादिशेषः इत्थं,
द्वयोः इकारयोः सवर्ण दीर्घत्वात् अभ्यासस्य सवर्णे इति इयङा तत्र इयङादेशः इय टिशति इत्येवं रूपं यथा स्यात् ओणेश्च अवोनिशति इति रूपं स्यात् तदा उच्यते न अनिष्टार्थः शास्त्र प्रवृत्ति भवितुमर्हति यतो हि शास्त्र प्रवृत्ति अनिष्टार्थ न भवति इष्टार्थ लाभाय एव प्रवर्तते शास्त्र प्रवृत्तेः स्थितिः तत्र कदा भवति इष्टार्थ लाभाय एवं स्थिते अत्र किं करणीयम् इति प्रश्नः जागर्ति अत्र कैयटनागशयोः अपि कथनं सम्यक्तया वर्तते तस्यापि परिशीलनम् आवश्यकं दृश्यते अत्र यदुक्तं वर्तते न वा वक्तव्यं पूर्वमागतं न वा प्रथमविज्ञाने हि द्वितीया प्राप्ति रद्वितीयत्वात् इति वार्तिके न वा वक्तव्यं किं कारण प्रथमविज्ञाने से द्वितीयस्य अप्राप्ति स्यात् इत्येव उक्तम् अनेन किम् आयातम् कैयटः कथयति अनेन असंभवः प्रदर्श्यते अर्थात कस्यापि द्वित्वादि प्राप्ति न स्यात् इत्यर्थः यस्य द्वितीयस्य एकाचः द्विर्वचनं विधेयं तस्य प्रथम द्विर्वचने कृते अद्वितीयत्वात् द्वितीय द्विर्वचनं न प्राप्नोति ननु यदि नियोगतः प्राक् प्रथम द्विर्वचनं स्यात् ततो अयं विरोधः स्यात् यदा तु पूर्वं द्वितीय द्विर्वचनं तदा विरोधाभावः स्यादेव प्रथम द्विर्वचनं कश्चन एवं शंकितवान् तदा उच्यते नैतदस्ति नित्यत्वात् प्राथम्यत्वात् क्रमवृत्तिक्रमे हेत्वभावात् पूर्वं प्रथम द्विर्वचनं भवति तत्र कृते तत्र अद्वितीयात् द्वितीय द्विर्वचनस्य अप्रसंगः भवति इति अनवकाशत्वं द्वितीय द्विर्वचनस्य अतः प्रथम द्विर्वचनं तो द्वितीय द्विर्वचनेन प्रथम द्विर्वचनं बाध्यते इति तस्य व्याख्यानं कृतवान् अग्रे तावत् यद् व्याख्यानं भाष्यकारस्य विद्यते यत् तद्यथा तद्यथेति तद्यथा इति कुत्र आयातम् तत्र कस्तर्हि तृतीयः तद्यथा द्वयोः आसेनयोः तृतीयः उपजायमाने न द्वितीयः द्वितीयः भवति अपितु तृतीयः भवति एवं रूपेण अत्र यदा द्वयोः पुरस्तान् मध्ये वा तृतीयः उपजायते तदा अयं दृष्टान्तः यदा तु परतः उपजायते तदा द्वितीयः द्वितीयः एव भवति अर्थात् यः कश्चन द्वयोः उपविष्टयोः कश्चन मध्ये आयाति पूर्वसदृशः तर्हि द्वितीयः तृतीयः भवति किन्तु जायमानः यः सः द्वितीयस्य अनन्तरम् आयाति चेत् तर्हि द्वितीयः द्वितीयः एव भवति प्रथमा प्रथमा भवति यः आयातः सः तृतीयः भवति इति तात्पर्यं वदति यदा द्वयोः पुरस्तान् मध्ये वा तृतीयः उपजायते तदा अयं दृष्टान्तः यदा तु परतः उपजायते अर्थात् द्वाभ्यां परः कश्चन जायते तदा द्वितीयः द्वितीयः एव भवति अतएव न किंचित उच्यते अकृते द्विवचनयो द्वितीयः तस्य भविष्य भवितव्यम् इति विषये वदति द्वितीयत्व निर्देशात् विशेष अनुपादानात् द्वितीयस्य निर्देशः भवति किन्तु कस्यचित् विशेषस्य उपादानं नास्ति इत्यर्थः उपादानं नाम ग्रहणम् अतएव अग्रे तत्र पुनः वदति अनारंभ सममेवं स्यात् कम
किं तात्पर्यमादाय अनारंभ समवा इति कथनं वर्तते? उच्यते सामर्थ्यात् अत्र विशेषः आश्रियते इति मत्वा अत्र कथितं वर्तते अनारंभ सममेवं स्यात्। तात्पर्यं किं वर्तते? यदा अट् धातुः वर्तते, ण्यन्त अट् धातुः अटयति, तो अटयितुम् इच्छति इति विग्रहे अत्र सन् प्रत्ययः अटिस इति जायते। अटिसो इत्यवस्थायां यदा द्वित्वादि कार्यं भवति तत् प्रथम द्विर्वचनम् अ इत्यस्य स्यात्, अट् अट् इति भवति। हलादिशेष इति कृते टकारस्य निवृत्तिः स्यात्। द्वितीय द्विवचनम् अट् अट् ततः हलादिशेषः, तत्र द्वयोः त्रयाणां वा अकाराणां पररूपे विशेषाभावात् द्वितीय द्विवचनम् अनर्थकं स्यात्। तात्पर्यं किमस्ति? यदा अट् इति प्रथम एकाचे वर्तते, अट् ईस इत्यवस्थायाम् अट् इत्यस्य द्वितीये सति अट् अट् इति भवति। हलादिशेषे अ अट् इति भवति। पुनः तस्य द्वितीये अट् अट् इति भवति द्वितीयस्य द्विर्वचने सति। तर्हि हलादिशेषे अ अट् इति भवति। पूर्वरूपे पररूपे कृते सति अट् इत्येव भवति। तर्हि तत्र द्वित्यादिविधानं पूर्वविधानं सर्वं व्यर्थं स्यात् इति तात्पर्यं वर्तते। अतएव द्वितीय द्विर्वचनम् अट् अट् तथा हलादिशेषः, तत्र द्वयोः त्रयाणां वा अकाराणां पररूपे विशेषाभावात् द्वितीय द्विर्वचनम् अनर्थकं स्यात्। हलादिशेषः द्वितीय द्विर्वचनम् इत्ययं क्रमः कथं लभ्यते? विपरीत क्रमः कस्मात् न भवति इत्यपि प्रश्नः उत्थापितः कैयटेन। समादधाति अपि स्वयमेव कैयट। उच्यते नित्यत्वात् पूर्वं हलादिशेषः भवति। द्वितीय द्विवचनं तु शब्दान्तर प्राप्त्या अनित्यं वर्तते। तद्धि कृते हलादिशेषे अटः प्राप्नोति। अकृते तु ट शब्दस्य अंतरंगात्वात् तु अतो गुण इति पररूपं सन्यतः इति इत्वस्य बाधकं मन्यते। इत्वं हि सनम अभ्यासं चापेक्षते इति बहिरंगम्। प्रागभ्यास विकारो अंगाधिकारः इति पक्षे इत्वम् आंगम न भवति इत्यपि उक्तं वर्तते। तत्र वारणादांगम बलवत् इत्यस्य अत्र प्रयोगः न भवति इति कैयटः प्रतिपादयति। सत्यपि वा इत्वस्य अंगत्वे नानाश्रयत्वात् आंगवारणयोरत्र परिभाषा अनुपस्थानम् इति भावः। तस्मात् सामर्थ्यात् अकृते प्रथम द्विर्वचने यह द्वितीयः तस्य द्विर्वचनेन भाव्यो तस्य द्विर्वचनं करणीयम्। स च प्रथम द्विर्वचने कृते द्वितीयः न भवति इति सामर्थ्यात् प्रथम द्विर्वचनं द्वितीय द्विर्वचनेन बाध्यते। अतः द्वितीय द्विर्वचनमे भवति। अतः अटि स इत्यत्र द्वितीय द्विर्वचनं यत् टी इति भवति तस्य उत्तम भवति। कृते प्रथम द्विर्वचने यह द्वितीयः तस्य द्विर्वचनं न अनर्थकम् इति मत्वा नानारंभ समम् इत्वम् इत्यादि कथितं वर्तते। असप्तम परिसमाप्ते अंगाधिकारात् आंगम इत्वं वर्तते। सामान्यत्वेन च वारणादांगम बलवत् इत्याश्रियते। न समानाश्रयांग वर्णम वर्ण विषयम इति इत्वमेव प्रवर्तते न पररूपम्। तत्र कृते द्वितीय द्विर्वचनं प्राप्नोति। अभ्यासा सवर्णे इति इयंग आदेशश्च तत्र नित्यत्वात् द्वितीय द्विर्वचनम् इयंगादेशे हि अनित्यः कृते द्वितीय द्विर्वचने नित्यत्वात् इत्वे च असवर्णे इति वचनात् इयंगः अप्रसंगात् तत्र इयंग न भवति। पुनः प्रश्नः भवति ननु परस्य कृतेपि इत्वे तस्य स्थानिवद्भावात् पूर्वस्य इयंग प्राप्नोति इति कश्चन दोषः उत्थापितः। उच्यते अत्र दोषः नास्ति, सवर्णे न भवति। सवर्णे तत्र कार्यं न प्रवर्तते। कथं?
अत्र प्रसज्य प्रतिषेधः आश्रियते। सवर्णे च यो विधिः स सवर्णस्य विधिर्भवति सवर्ण विधौ स्थानिवत्व प्रतिषेधात् इयङः अप्रसंगात् इयं तत्र न भवेत्। एवं अत्र विचारः भवति। अग्रे तावत् यत् भाष्यग्रन्थे लिखितं वर्तते अत्र द्वयोः इकारयोः सवर्ण दीर्घत्वम् अभ्यास सवर्णे इति इयङादेशः यदुच्यतं तद्विषये वदति भाष्यकारः। अथ परस्य इयङादेशः कस्मान्न भवति उच्यते अंतरंगात्वात् पूर्वम् एकादेशं मन्यते एकादेशस्य तु अभ्यासह्रस्वत्वं विशेषाभावात् न उक्तम्। यटिषति अस्यामपि प्रक्रियां न द्वितीय दुर्वचने विशेषः अकृतेपि तस्मिन् एतद् रूपलाभात् प्रथम दुर्वचने कृते हलादिशेषः इत्थम् इयञ्च इति कार्य प्रवर्तनात् अतएव अन्येषां ग्रन्था इत्थम् परस्य इयङादेशे द्वयोः इकारयोः सवर्ण दीर्घता इयटिषति एतद् रूपं यथा स्यात् इति तत्र कैश्चित् तत्र समाहितम्। तदा उच्यते युक्त एव अयं ग्रन्थः वारणादाङ्गं बलवत् इति परस्य इकारस्य इयङाभाव्यं न तु एकदेशेन अर्थात् इयं तत्र भवति एकादेशः न भवति तस्मिन् कृते एकादेशः तस्य तु अन्तवद्भावात् ह्रस्वत्वं न भवति। कथं नाभ्यासादीनां ह्रस्वत्वे अत्र अभ्यासादीनां ह्रस्वत्वे तत्र किम् अत्र अन्तवद्भावः न भवति इति अन्तादिवद्भाव प्रतिषेधात् इत्येवं कैयटः भाष्यग्रन्थं सम्यक्तया अत्र विचारितवान्। अग्रे तावत् भाष्यग्रन्थः भवति तत्र पूर्वं वार्तिकग्रन्थः यथावादिविकारे लोन्त्यविकाराभावः। अत्र पुनः विचारः प्रवर्तितः वर्तते। यथावा आदिविधौ अलोन्त्यविधिर्न भवति यत्र आदिविधिः तत्र अलोन्त्यविधिः न भवति एवं द्वितीय द्विर्वचनेन प्रथम द्विर्वचनं न भविष्यति। यदा आदिविधिः वर्तते तदा अन्त्यविधिः न भवति एवं यदा द्वितीय द्विर्वचनं भवति तदा प्रथम द्विर्वचनं भवति इति कश्चन प्रतिपादितवान्। तस्य विषये उच्यते विषमः उपन्यासः अर्थात् यः यत् कथनं वर्तते तत्तर्कसङ्गतं नास्ति। कथमिति न प्राप्ते अलोन्त विधौ आदिविधिः आरभ्यते स तस्य बाधको भवति। यतोहि तत्र अलोन्त विधेः अवश्य प्राप्तौ आदिविधिः आरभ्यते अतः स आदिविधिः अलोन्त विधेः बाधकः भवति। उच्यते इदमपि एवं जातीयकम् न प्राप्ते प्रथम द्विर्वचने अर्थात द्विर्वचनस्य अवश्य प्राप्तौ द्वितीय द्विर्वचनम् आरभ्यते तत्र द्वितीय द्विर्वचनं प्रथम द्विर्वचनस्य बाधकं भवति। यद्यपि उच्यते असति खल्वि संभवे बाधनं भवति अस्ते संभवे यदुभयं स्यात् तदा किं करणीयम् उच्यते नैतदस्ति एवं नास्ति सत्ये समवे बाधनं भवति सत्ये समवे बाधनं भवति तद् यथा तत्र उदाहरणं लौकिकम् उदाहरणं दत्तवान् भाष्यकारः दधि ब्राह्मणेभ्यो दीयतां तर्कं तक्रं कौण्डिन्याय अत्र एवं विभक्तुमर्हति यदा सर्वेभ्यः ब्राह्मणेभ्यः दधि दीयते तर्हि कौण्डिन्यः अपि ब्राह्मण एव सोऽपि दधिदानं प्राप्नुयात् अनन्तरं तक्रमपि प्राप्नुयात् तक्रं कौण्डिन्याय इति कथनस्य सत्त्वात्। तो अत्र सत्यपि दधिदानस्य समवे तक्रदानं निवर्तकं भवति। एवं यहापि सत्यपि संभवे प्रथम द्विर्वचनस्य द्वितीय द्विर्वचनं बाधकं भविष्यति इति लोके रीतिः दृश्यते।
अतः अत्र प्रथमस्य द्विवचनस्य प्राप्तिः द्वितीय एकाच द्वित्व प्रकरणे न संभवति इति कथनस्य आशयः। एवं अत्र कैयटः अपि किञ्चित् वक्ति यथा वेति इति प्रतीकमादाय यथा वा आदिविकारे अलोन्त्य विकाराभावः इत्यर्थः। कैयटः कथयति भवतु द्वितीयस्य इति जातिनिर्देशः तथापि सामान्यविहितस्य विशेषविहितम् असत्यपि विरोधे बाधकं भवति। यथा द्वीपम् इत्यादौ आदेः परस्य इत्यादेः विधीयमानमपि इत्थम् अन्त्यस्य न भवति। एवं इहापि द्वितीय द्विवचनं विधीयमानं प्रथमस्य न भवति। ननु च अपः इत्येका षष्ठी नादेः परस्य इत्यादि अलम अनुसंहृता इति कुतः अलोन्त्यस् प्रसंगः इति अत्र अपः इति विषये अत्र कथितवान्। उच्यते इह तु प्रथमस्य द्वितीयस्य इति च षष्ठी द्वय संभवात्। अतः प्रथमस्य इत्यपि षष्ठी द्वितीयस्य इत्यपि षष्ठी, तो षष्ठी द्वय संभवात् उभयो प्रसंगा आगच्छति इति कश्चन वदति। तदा उच्यते नैतदस्ति। अपः इत्येकापि षष्ठी वचनद्वय प्रामाण्यात् आद्यन्तौ उपसंह्रियेत। अपः आद्यन्तयोरित्वं भवति एवं रूपेण स्यात्। तो एकस्मात् धिग्रहणकवाक्यात् लक्ष्य संस्कारकम् अनेकं प्रियवाक्यम् उपप्लवते यथा लक्ष्यम्। तत्र एवं भवति। अतः अत्र यदा प्रथमस्य द्विवचनं तदा एकाच्युदे प्रथमस्य इत्यस्य उपप्लवनं स्यात्। यदा द्वितीयस्य द्विवचनं तदा द्वितीयस्य अजादिर्द्वितीयस्य इत्यस्य उपप्लवनं स्यात्। तत्र प्रथमस्य उत्प्लवनं न भवेत्यर्थः। अतएव अत्र नागेश अत्र समादधाति यत् एवं चक्रे प्रथम द्विवचने द्वितीय द्विवचनस्य चारितार्थेपि यत्र यत् द्वितीय द्विवचन प्राप्तिः तत्र अवश्यं प्रथम द्विवचन प्राप्तिः येन प्राप्ति इत्यनेन तस्य बाधा भवति। यथा आदेर् इत्यनेन अन्त्यस्य इत्यस्य प्रतिषेधः भवति। अग्रे तावत् भाष्यकारः वदति तत्र पूर्वस्याचः निवृत्तौ व्यञ्जनस्य अनिवृत्तिर् वक्तव्या अटिटिशति इति। व्यञ्जनस्य अनिवृत्तिः अत्र वक्तव्या। अचः निवृत्तौ पूर्वस्य अचः निवृत्तौ व्यञ्जनस्य अनिवृत्तिर्वक्तव्या। यथैव अचः निवृत्तिर्भवति एवं व्यञ्जनस्यापि यत्र प्राप्नोति किन्तु तत्र तस्य निवृत्तिः व्यञ्जनस्य अनिवृत्तिः वक्तव्या। एवं रूपेण अत्र विचारः भूयान् वर्तते। अत्र अग्रे तत्र विचारस्य अतिरिक्तं स्वरूपं वर्तते कृत्वा ते ब्रह्मते सर्वेभ्यो नमः। जयतु संस्कृतं जयतु भारतम्।